श्रीमान् वेङ्कटनाथार्यः कवितार्किककेसरी वेदान्ताचार्यवर्यो मे सन्निधत्तां सदा हृदि। कल्पलतिगामवधिं क्षमायाः स्वेच्छावराहमहिषीं सुलभानुकम्पां विश्वस्य मातरमकिञ्चन कामधेनुं विश्वं भरामशरणशरणं प्रपद्ये। त्वां व्याहृति प्रथमतः प्रणवप्रियं ते संवेदयति अखिलमन्त्रगणस्थमेव इत्थं प्रतीत विभवामितरेष्विदानीं स्तोतुं यथावदवनेक इवार्हति त्वाम्। नित्यं हिताहित विपर्ययबद्धभावे त्वत्पेक्षणैक विनिवर्त्य बहुव्यपाये मुग्धाक्षरैरखिलदारिणि मोदमाना मातस्तनन्धय धियं मयि वर्तयेथाः। सङ्कल्पकिङ्करचराचरचक्रवालं सर्वाधिशायिनम् अनन्तशयस्य पुंसः भूमानमात्मविभवैः पुनरुक्तयन्ति वाचाम भूमिरपि भूमिरसि त्वमेका। वेदस्त्रिणावधिविहारपरिच्छदं ते विश्वं चराचरतया व्यतिभिद्यमानम् अम्ब त्वदाश्रिततया परिपोषयन्ति विश्वम्भरस्य दयितासि तदेकनामा। सर्वं सहेत्यवनिः इत्यचलेति मातः विश्वं भरेति विपुलेति वसुन्धरेति अन्यानि चान्यविमुखानि अभिधानवृत्त्या नामान्यभूनि कथयन्ति तवानुभावम्। पाञ्क्षिपन् प्रसवितासु मनोगणानां प्रच्छाय शीतलतलप्रदिशन् फलानि त्वत्सङ्गमाद्भवति माधवि लब्धपोषक शाखाशतैरधिगतो हरिचन्दनोऽसौ। स्मेरेण वर्धितरसस्य मुखेन्दुना ते निःस्पन्दतां विजहतो निजया प्रकृत्या विश्रान्तिभूमिरसि
तत्त्वतरङ्गपङ्क्तेः वेलेव विष्णुजलधेः अपृथग्भवन्ति। स्वाभाविके वसुमति श्रुतिभिर्विभावे पत्युर्महिम्नि भवतीं प्रतिपन्नवासाम् शङ्के विमानवहन प्रतिमा समानाः स्तम्भेरमप्रभृतयोऽपि वहन्ति सत्त्वाः। प्रणयानुरोधात् वक्षस्थलेन वरुणालयराजकन्या विश्वम्भरे बहुमुखप्रतिपन्नभोगः शेषात्मना तु भवतीं शिरसा दधाति। क्रीडावराकदयिते कृतिनक्षितीन्द्राः सङ्क्रन्दनस्तत् इतरेऽपि दिशामधीशाः आमोदयन्ति भुवनान्यलिकाश्रितानाम् अम्बत्वदङ्घ्रिरजसां परिणामभेदैः। भूतेषु यत्त्वदभिमानविशेषपात्रम् पोषं तदेव भजतीति विभावयन्तः भूतं प्रभूतगुणपञ्चकमाद्यमेतत् प्रायो निदर्शनतया प्रतिपादयन्ति। कान्तस्तवैष करुणाजलदिः प्रजानाम् आज्ञातिलङ्घनवशात् उपजातरोषः अन्नाय विश्वजननि क्षमया भवत्या सर्वावगाहनसहा उपयात्यवस्था। आश्वासनाय जगतां पुरुषे परस्मिन् आपन्नरक्षणदशाम् अभिनेतु कामे अन्तर्हितेतरगुणात् अबलास्वभावात् औदन्वते पयसि मज्जनमभ्यनैषीः। पूर्वं वराहवपुषा पुरुषोत्तमेन प्रीतेन भोगि सदने समुदीक्षितायाः पादागताः प्रलयवारिधयस्तवासन् उद्वाहमङ्गलविदेहे उचिता मृदङ्गाः।
विलंगिनि विभोः प्रलयाम्बुराशौ वेशन्तलेश इव मातुमशक्यमूर्तेः सद्यः समुद्रवसने सरसैरकाशीः आनन्दसागरमपारमपाङ्गपादैः विदारित महासुरशोणिताङ्कैः अङ्गैः प्रियस्तवदधे परिरम्भलीला सा ते पयोधि जलकेलिसमुत्थितायाः सैरन्ध्रिकेव विदधे नवमङ्गरागम् अन्योन्यसंवलनदृङ्विततुर्यघोषैः संवर्तसिन्धुसलिलैः विहिताभिषेक एकादपत्रयसि विश्वमिदं गुणैः स्वैः अध्यास्य भर्तुः अधिकोन्नतमं सपीठम् रुचिरे भुजमध्यभागे पर्यायमुक्तिकवति पृषतैः पयोधेहे तापानुबन्धशमनी जगतां त्रयाणां तारापथे स्फुरसि तारकितानि शैव शुभदटिगुणजालरम्यैः देवेश दिव्यमहिषीं धृतसिन्धुतोयैः जीमूतरत्नकलशैः अभिषिञ्जति द्यौः मानां रत्नाकरेण रुचिरां रशनागुणेन मातस्त्रिलोकजननीं वनमालिनीं त्वां मायावराहमहिषीं अवयन्ति सन्तः निष्कण्टकप्रशमयोगनिषेवणीया छाया विशेषपरिभूतसमस्ततप स्वर्गापवर्गसरणिं भवती मुशन्ति स्वच्छन्दसूकरवधूं अवधूतपङ्का गण्डोज्ज्वला
गगन कुंडल दर्शनीयां शैलस्तनीं तरल निर्जर लंबगारां श्यामां स्वदस्त्रियुग सूकरगेहिनी त्वं व्यक्तिं समुद्रवसनां उभयं बिभर्षि। निःसंशयैहि निगमसीमनि विष्णुपत्नी प्रख्यापितं भृगुमुखैहि मुनिभिः प्रतीतैहि पश्यन्त्यनन्य परधीरस संस्कृतेन संतः समाधि नयनेन तवानुभावम्। चोदिता करुणया चतुरः पुमर्थान् व्याधल्वती विविध मंत्र गणोपगीता संचिन्त्य सेव सुमति स्थिर भक्ति बन्धैः अन्तर्बहिश्च बहुधा प्रणिधान दक्षैः। क्रीडा गृहीत कमलादि विशेष चिह्नां विश्राणिता भयकरां वसुधे सभूतिं दौर्गत्य दुर्विष विनाश सुधा नदी त्वां संजिल्दयन् हि लभते धनदाधिकारम्। कल्मष परं परितातमर्षात् उत्तंसितेन हरिमञ्जलिनाप्यदृश्यम् आगस्मिकोऽयमधिगम्य यति प्रजानाम् अम्ब त्वदीय करुणा परिणाम एव। प्रत्येकमब्दनियुतैरपि दुर्व्यपोहात् प्राप्ते विपाकसमये जनितानुतापात् नित्यापराध निवहाच्चकितस्य जन्तोः गन्तुं मुकुन्दचरणौ शरणं क्षमे त्वम्। प्राणाभिसन्धिसुभगेऽपि सदा मुकुन्दे संसारतन्द्रवहनेन विलम्बमाने रक्षाविधौ तनुभृताम् अनघानुकम्पा मातः स्वयं वितनुषे महतीमपेक्षाम्। धर्मद्रुहं सकलदुष्कृतिसार्वभौमम् आत्मानभिज्ञम् अनुतापलवोज्जितं मां वैतानसूकरपतेः चरणारविन्दे सर्वं सहेननु समर्पयितुं क्षमात्वम्। तापत्रयीं निरवधिं भवती दयार्द्राः संसारकर्मजनितां सपदि क्षिपन्तः मातर्भजन्तु मधुरामृतवर्षमैत्रीं मायावराहदयिते मयिते कटाक्षाः।
पत्युर्दक्षिण पाणि पंकज पुटे विन्यस्त पादाम्बुज वामं पन्नग सार्वभौम सदृशं पर्यंकयन्ति भुजं पोत्रस्पर्शल सत्कपोल फलक फुल्लारविन्देक्षण सामे पुष्यतु मंगलान्यनुदिनं सर्वाणि सर्वं सह। अस्येषाना जगत इति या श्रूयते विष्णुपत्नी तस्या स्तोत्रं विरचितमिदं वेंकटेशेन भक्त्या श्रद्धा भक्ति प्रचय गुरुणा चेतसा संस्तुवानः यत्यत्काम्यं सपदि लभते तत्र तत्र प्रतिष्ठा। कवितार्किक सिंहाय कल्याण गुणशालिने श्रीमते वेंकटेशाय वेदांत गुरवे नमः।